एक समय शिव जी ने पार्वती से कहा, हे कल्याणी, तुम कोई ऐसा साधन बतलाओ जिससे कलयुग में प्राणियों का कल्याण हो। तब पार्वती ने कहा, हे देवों के देव, सप्तश्लोकी दुर्गा एक ऐसा साधन है जिससे कलयुग में सभी प्राणियों का कल्याण हो सकता है। वह इस प्रकार है। शिवोवाच, देवी त्वं भक्त सुलभे सर्वकार्य विधायिनी कलौ हि कार्य सिद्ध्यर्थ मुपायं ब्रूहि यत्नतः। देव्युवाच, शृणु देव प्रवक्ष्यामि कलौ सर्वेष्ट साधनं मया तवैव स्नेहानाप्यम्बास्तु ते प्रकाश्यते। आंगस्य श्री दुर्गा सप्त श्लोकी स्तोत्र मंत्रस्य नारायण ऋषि अनुष्टुप छंद श्री महाकाली महालक्ष्मी महासरस्वत्यो देवता श्री दुर्गा प्रीत्यर्थम सप्त श्लोकी दुर्गा पाठे विनियोग। ओम ज्ञानीनाम विचेतांसि देवी भगवती हिषा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेष जन्तो स्वस्थै स्मृता मतिमती वसुभां ददासि। दारिद्र्य दुख भय हारिणी का त्वदन्या सर्वोपकार करणाय सदार्धचित्ता। सर्वमंगल मंगले शिवे सर्वार्थ साधिके शरण्ये त्र्यंबिके गौरी नारायणी नमोस्तुते। शरणागत दीनार्त परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते। सर्व स्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वमाश्रिताः प्रयान्ति। सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तया कार्यमस्मद्वैरी विनाशनम्। इति श्री सप्तश्लोकी दुर्गा संपूर्णा।